सहनाववतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम शांति शांति शांतिः। अंभस्य पारे फ्रॉम महानारायणोपनिषत्। अंभस्य पारे भुवनस्य मध्ये नाकस्य पृष्ठे महतो महीयान् शुक्रेण ज्योतिगुंषि समनुः प्रविष्टः प्रजापतिश्चरति गर्भे अन्तः यस्मिन्निदगं सञ्च विचैति सर्वं यस्मिन् देवा अधिविश्वे निषेदुः तदेव भूतं तदुभव्यमा इदं तदक्षरे परमे व्योमन् येनावृतं कंच दिवं महीं च येनादित्यस्तपति तेजसा भ्राजसा च यमन्तः समुद्रे कवयो वयन्ति यदक्षरे परमे प्रजाः यथ प्रसूता जगतः प्रसूति तो येन जीवान् व्यचसज्ज भूम्यां यदोषधीभिः पुरुषान् पशुभश्च विवेश भूतानि चराचराणि अधः परं नान्यदनीयसगं हि परात् परं यन्महतो महान्तम् यदेकमव्यक्तमनन्तरूपं विश्वं पुराणं तमसः परस्तात् तदेवर्तन्तदु सत्यमाहुस्तदेव ब्रह्म परमं कवीनाम् इष्टापूर्तं बहुधा जातं जायमानं विश्वं बिभर्ति भुवनस्य नाभिः तदेव अग्निस्तद्वायुस्तस्सूर्यस्तदुश्चन्द्रमाः तदेव शुक्रममृतं तद्ब्रह्म तदापः स प्रजापतिः सर्वे निमेषा जग्निरे विद्युतः पुरुषादधी कलामुहूर्ताः काष्ठाश्चाहोरात्राश्च सर्वशः अर्धमासा मासा ऋतवः संवत्सरश्च कल्पन्ताम् स आपः पृथुघे उभे इमे अन्तरिक्षमथोऽसुवः नैनमूर्ध्वन्न तिर्यञ्चन्न मध्ये परिजग्रभत् तस्येषे कश्चन तस्य नामा महद्यशः न सन्दृशे तिष्ठति रूपमस्य न चक्षुषा पश्यति कश्चनैनं हृदा मनीषा मनसाभिक्लप्तो येनं विद्रमृतास्ते भवन्ति अद्भ्यः सम्भूतो हिरण्यगर्भ इत्यष्टौ एष हि देवः प्रदिशोऽनु सर्वाः पूर्वो हि जातः स उगर्भे अन्तः स विजायमानः स जनिष्यमाणः प्रत्यङ्मुखास्तिष्ठति विश्वतो मुखः विश्वतश्चक्षुरुत विश्वतो मुखो विश्वतो हस्त उत विश्वतस्पात् स बाहुभ्यां नमति सम्पतत्रैद्या वा पृथिवी जनयन् देव एकः वेनस्तत्पश्यन् विश्वा भुवनानि विद्वान् यत्र विश्वं भवत्येकनीलम् यस्मिन्निदगं सञ्च विचैकगं सवोतः प्रोतश्च विभप्रजासु प्रतद्वोचे अमृतन्नु विद्वान् गन्धर्वो नाम निहितं गुहासु त्रीणि पदानि हिता गुहासु यस्तद्वेद सवितुः पिता सत् स नो बन्धुर्जनिता स विधाता धामानि वेदा भुवनानि विश्वा यत्र देवा अमृतमानशानाः स्तुतीये धामा न्यभ्यैरयन्त परिद्यावा पृथिवी यन्ति सद्यः परिलोकान् परिदिशः परिस्सुवः ऋतस्य तन्तुं विततं विश्रुत्य तदपश्यत्तदभवत् प्रजासु परीत्य लोकान् परीत्य भूतानि परीत्य सर्वाः प्रदिशो दिशश्च प्रजापतिः प्रथमजा ऋतस्यात्मनात्मानमभिसम्बभूव सदस्सस्पतिमद्भुतं प्रियमिन्द्रस्य काम्यं स निम्मेधा मयाशिषम् उद्दीप्यस्वजातवेदोपघ्नन् निर्वृतिं मम पशुगश्च मह्यमावह जीवनञ्च दिशो दिश मानो हिगंसेज्जातवेदो गामश्वं पुरुषं जगत् अभिभ्रदग्न आगहिष्यमा परिपातया। ओम शांति शांति शांति।